हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सस्त्यश्वकः सुभद्रिकाङ्कां पीलवासिनीं गणेशाम्बिकाभ्यां नमः। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयम् ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुता मृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तु तोयम् ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा
तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयम् ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलम् ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुता मृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः।
पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्तां ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय पितृभ्यो नमः पूर्वजेभ्यो नमः कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते
ते गृह्णन्तु शुभं फलम्। ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुष्वसुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलम्। ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुष्वसुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा
मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयम्। ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्य तृप्तिं हि चिरं भजन्ताम्। ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः। धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः। आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः। यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही। मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही। अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयम्। ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा। ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलम्। ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः। ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः। गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयम्। ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्य तृप्तिं हि चिरं भजन्ताम्। ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः। धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः
आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्य तृप्तिं हि चिरं भजन्तां ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा
अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयम् ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलम् ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय पितृभ्यो नमः पूर्वजेभ्यो नमः कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः
मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्तां ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय पितृभ्यो नमः पूर्वजेभ्यो नमः कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः
ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाता ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय पितृभ्यो नमः पूर्वजेभ्यो नमः कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाता ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः
क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्य तृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयं ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलं ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः गोत्रे मदीये विसुता मृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तुतोऽयं ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्य तृप्तिं हि चिरं भजन्ताम् ये बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम्
आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे। ॐ यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतं कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। पितृभ्यो नमः, पूर्वजेभ्यो नमः। कव्यवाडनलः सोमो यमश्चैवार्यमा तथा अग्निष्वात्ताः सोमपाश्च तथा बर्हिषदश्च ये तर्पितास्तृप्तिमायान्तो शाश्वतीं गोप्रसादतः यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। पिता पितामहश्चैव तथैव प्रपितामहः माता पितामही चैव तथैव प्रपितामही। मातामहः प्रमातामहो वृद्धप्रमातामहः मातामही प्रमातामही वृद्धप्रमातामही। अक्षय्यां तृप्तिमायान्तु गोलाङ्गलच्युतोदकैः त्रिकं मातामहाद्यं च मातामह्यादिकं त्रयम्। ते च ताश्च प्रदत्तं मे स्वीकुर्वन्तु जलं मुदा। ये मृता वै पृथिव्याश्च मातुलाः श्वशुरास्तथा आचार्या गुरुमित्राद्यास्ते गृह्णन्तु शुभं फलम्। ये च सम्बन्धिनः पुत्रा वह्निदाः विवर्जिताः अपमृत्युमृता ये च मातृवंशे च ये मृताः गुरुश्वशुरबन्धूनां ये चान्ये बान्धवाः मृताः। ये मे कुले लुप्तपिण्डाः क्रियालोपगताश्च ये विरूपा आमगर्भाश्च ज्ञाता ज्ञाताः कुले मम ते सर्वे तृप्तिमायान्तो गोपुच्छोदकतर्पणैः। गोत्रे मदीये विसुतामृता ये गोत्रे च मातुर्मम ये विपन्नाः गर्भच्युताः श्राद्धविवर्जिताश्च तेभ्यः स्वधानेन जलेन कृत्वा मृदग्निवज्रादिजलादिशस्त्रैः विषाणदन्तैर्नखरैर्भुजङ्गैः पञ्चत्वभावं विगतश्च ये च तेभ्यः प्रदत्तं शिवमस्तु तोयम्। ये रौरवादौ नरके निमग्नाः क्रियाविलुप्ताश्च कृतोपकाराः जन्मान्तरे ये मम सङ्गताश्च ते क्षय्यतृप्तिं हि चिरं भजन्ताम्। ये बान्धवा बान्धवा येऽन्यजन्मनि ये बान्धवा बान्धवा वा येऽन्यजन्मनि बान्धवाः ते सर्वे तृप्तिमायान्तु गोपुच्छोत्पृष्टवारिभिः। धेनुपुच्छं करे कृत्वा तर्पणं च करोति यः आत्मानं तारयेद्विषे दशपूर्वान् दशापरान् सन्तर्पिता मया ये च गोपुच्छोदकतर्पणैः। आयुर्वृद्धिं तथा तुष्टिं मेधां सन्ततिमुत्तमाम् आरोग्यं धनलाभश्च सन्तुष्टाश्च ददातु मे।